ओम्यस्ते मन्यो वीधुद्वज्रसायक सहवोज पुष्यरे विश्वामानुषक साख्या मदा समार्यन्त्वया आयुजा सहस्कृते नसहा सा सहस्वता मन्युरिन्द्रो मन्युरेवासा देवो मन्युर्होता वरुणो जातवेदाः मन्युं विशायीलते मानुषीर्या पाहिनो मन्यो तपासा सजोषाः अभीः मन्यो तव सस्तवीयान् तपासा युजा विजाहि शत्रून् अमित्रः वृत्रः दस्युः च विश्वावसून्या भारात्वन्नः त्वं हि मन्यो अभिभूत्योजा स्वयम्भूर्भामो अभिमातिशाहः विश्वचरषणिस्सहोरिः सह आवानस्मास्वोजप्रतान सुधेहि अभागः सन्न पपरे एतो अस्मितवक्रत्वात् विशस्य प्रचेतः तन्त्वा आमन्यो अग्रदुर्जेहीळाहं स्वातनोर्बालदेया आयमेहि अयन्ते अस्म्युपमेह्यर्वान् प्रतीचीनः साहुरे विश्वधायः मन्यो वज्रिन्नभिमामा वा वृत्स्वहना वदस्यूङ्गतवो ओध्यापेः अभिप्रेहि दक्षिणतो भावा मेधा वृत्राणि जङ्घना बभूरि जुहोमी ते धरुणं मध्वो अग्रामुभूपांशप्राचमापीभाव त्वया आमन्यो सरथामारुजन्तो हर्षामाणासो धृजतारुत्वः तिग्मेषा वायुधा संशिषा न अभिप्रयं तुनरो अग्निरूपाः अग्निरीव मन्यो द्विषितस्सहस्वसेनादीर्नः सहुरे भूतये एधि हत्वाय शत्रून् विभाजस्व वेदवोजो मिमानो विमृधो नुदस्व सहस्वमन्यो अभिमातिमस्मे रुजन् नृणन्त्वान्नन्त्वै शत्रून् उग्रन्ते भाजो नङ्गारोशिवशंसेकजत्वम् घोषम् विजयाय कृण्महे विजये च कृन्दाय वा नमो प्रभो अस्माकम् मन्यो अभिभावेहा प्रियन्ते नाम सहरे गणेमसि विद्मातमुष्यता आबभूत आहूत्या सहज वज्रसायक सहो विभर्ष विभूत उत्तरम् कृत्वा नो मन्यो सन्मेध्ये महाधनस्य पुरुभूत संसृजि समाकृतमस्मभ्यम् दत्ताम् वरुणश्च मन्यः धियम् ददा न हृदयेषु शत्रवः परा आजितासो अपनिलायन्ताम्